ॐ श्री परमात्मने नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच, ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसि वमे, तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच, लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नग, ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते, न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्, कार्यते यवचः कर्म सर्वप्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्वेन्द्रियाणि मनसा नियज्ञारभतेऽर्जुन, कर्मेन्द्रियकर्मयोगमसक्त स विशिष्यते। नियतं कुरु कर्म त्वं कर्म जायो य कर्मण, शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मण। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धन, तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापति, अनेन प्रसविष्यद्वं मेषवोस्तिष्ठकामधुक्। देवान् भावयतानेन ते देवा भावयन्तु वा, परस्परं भावयन्तः श्रेयपरमवाप्स्यत। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविता, तैर्दत्थान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव स। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषै, भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भव, यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्ये ब्रह्माक्षरसमुद्भवं, तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रे नानुवर्तयतिहय, अघायुरिन्द्रया रामो मोघं पार्थ स जीवति। यस्मात्मरतिरेव स्यादात्मतृप्तश्च मानव, आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृते नार्थो न कृते नेह कश्चन, न चास्य सर्वभूतेषु कश्चिदर्थव्यपाशय। तस्मादसक्तः सततं कार्यं कर्म समाचर, असक्तो याचरन् कर्म परमाप्नोति पुरुष। कर्मणैव हि संसिद्धे मास्थिता जनकादयः, लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठस्तत्तद्देवेतरो जनः, स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन, नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। न हि ह्ययं न वर्तेयं जातु कर्मण्यतन्द्रित, मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वश। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं, शङ्करस्य च कर्ता च मुपहन्यामि महाप्रजा। सक्ता कर्मण्यविद्वांसो यथा कुर्वन्ति भारत, कुर्याद्विद्वांस्तथा सक्तश्चिकीर्षु लोकसङ्ग्रहं। न बुद्धिभेदं जनये दज्ञानां कर्मसङ्घिनां, जोषयेत्सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वश,
अहंकार विमूढ़ात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा च सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दन् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यादात्मचेतसा निराशिर्निर्ममो भूत्वा युध्यस्व विगतज्वर ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मेत्मतम् सर्वज्ञानविमूढास्ताद् विद्धि नष्टा न चेतसा सदृशं चेष्टते स्वस्य प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितो तयोर्नवशमागच्छेत् तो ह्यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुण परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुष अनिच्छन्नपि वार्ष्णेय बलादिव नियोजिता श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भव महाशनो महापाप्मा विद्येनमिह वैरिणं धूमेनाव्रियते वह्निर्यथा दर्शो मलेन च यतुल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धे रस्याधिष्ठान्नमुच्यते एतिर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात्त्वमिन्द्रियाण्यादो नियम्य भरतर्षभ पाप्मानं प्रजहीयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहो रिन्द्रियेभ्य परं मन मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु स एवं बुद्धे परं बुद्ध्वा संस्तभ्यातात्मनात्मना जहि शत्रुं महाबाहो कामरूपं दुराचदम् ॐ तत्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः।